अस्मिन् चलचित्रे लेखनविधानत्रयस्य विमर्शा क्रियते किञ्च किमपि वाक्यं स्वीकरोतु देवनागर्यां मध्ये सन्धिर्भवति तत्र रिक्तस्थानस्य योजने विकल्पत्रयं मया दृश्यते प्रथमान्तावत् हरिरस्ति इति उदाहरणवाक्यं स्वीकरोतु तत्र हरिरस्ति इति सन्धिं कृत्वा रिक्तस्थानमपि योजयित्वा एवं लिखितुं शक्यते द्वितीयं विधानं तावत् सन्धिमकृत्वा लेखनं हरिः अस्ति इति तृतीयविधानं हरिरस्ति इति सन्धिं कृत्वा रिक्तस्थानं मध्ये अयोजयित्वा लेखनं न योजयित्वा लेखनं मह्यं तु प्रथमविधानं बहु रोचते अस्मिन् विषये काचित् चर्चा जाता तस्मिन् विषये मया इदं चलच्चित्रं क्रियते किञ्च स्वपक्षस्य निरूपणार्थं किञ्चन पत्रं लिखितं मया परं तु तत्र शब्दस्य श्रवणेन बहु प्रयोजनं वर्तते मम चिन्तनस्य अवगमने तदर्थम् एतत् चलच्चित्रं मया रच्यते प्रथमतः प्रायः अतः अहं मम पत्रमेव पठामि यथा लिखितं प्रथमतः प्रायः सर्वत्र वस्तुतो वाक्यानां लेखने रिक्तस्थानेषु दर्शितेष्वपि उच्चारणे तत्कारणात् विरामो न लक्ष्यते उदाहरणाय गतवाक्यमुक्त्वा पश्यतु साधारणरीत्या केवलं स्टार् स्टार् इति चिह्नेन च कामा इति चिह्नेन सूचितयोस्थानयोश्च विरामोऽनुभूयते स्वरव्यत्ययस्तु यथासाधारणं भिन्नपदेषु दृश्यते तत्र न किमप्युच्यते कदाचित् तच्छिह्नाभावेऽपि विरामो लक्ष्यते परं तु तद्रिक्तस्थानस्य कारणादेव इति न वक्तुम् अर्हामः प्रायः तत्र विरामचिह्नयोजनं श्रेयस इति वचनं तु साधु स्यात् आङ्ग्लिकेऽपि तथैव ऐ वेण्ट् टु हियर् अ कान्फ़रेन्स् काल् बट् इट् वास् सो नाय्सि दट् ऐ क्विट् इति वाक्यं सस्वरं यथासाधारणमुक्त्वा परीक्षतां तत्रापि न कुत्रापि विरामो लक्ष्यते एवं रिक्तस्थानात् पृथक् पठनं नाम विरामस्वीकृतिरिति सूचिता चेत्तर्हि हरिरागतः इत्यादौ पृथक् पठनस्य सम्भावना एव नास्ति सर्वासु भाषासु इयमेव स्थितिः लेखने पदयोर्मध्ये रिक्तस्थानयोजनेन विनावचनं शीघ्रपठनं स्पष्टतरञ्च भवति इति कृत्वा रिक्तस्थानयोजनपद्धतिराश्रिता उच्चारणनिमित्तं तु भिन्नचिह्नाः कामा सेमिकोलन् दण्डः इत्यादयः प्रयुज्यन्ते एवं प्रथमबिन्दुः रिक्तस्थानेन उच्चारणपरिवर्तनं न भवति विरामस्वीकृतिर्न भवति इति प्रथम बिन्दुः द्वितीयबिन्दुस्तावत् एवं विरामाभावे सन्धिकार्यं त्वनिवार्यमेव अस्ति अनिवार्यम् अस्ति वाक्यसंस्कारः वाक्ये संस्कृतत्वम् अन्यथा न पूर्णा अत्र संहितैकपदे नित्याधातूपसर्गयोः नित्यासमासे वाक्ये तु सा विवक्षामपेक्षते इति श्लोकस्य अर्थं विवर्णयन् हरिनारायणो नाम कश्चन विद्वान् एवम् अवोचत् वाक्येषु नियतरूपेण दृश्यमाने अनुस्वारसन्धौ नियतत्वस्य विषये वादे जाते किमुक्तवान् सः विवक्षाधीनं सन्धिकरणमिति वैकल्पिकत्वस्याशयः श्लोके श्लोकार्धे श्लोकान्ते च विरामो भवति इति तत्र वाक्ये सर्वथा सन्धिकरणमेव श्लोकरूपेण पठनसौकर्याय प्रभवति एवमेव भाषणे विरामादिसूचकान्येव वाक्यांशबोधकतया प्रयोक्तुं शक्यन्ते यथा भाषान्तरेषु इति हेतोः विरामचिह्नं विना सन्धिरहितः प्रयोगः भाषणे पठने चासौकर्याय भवति इति व्यवस्था लेखनेऽपि योज्यते एव इयं मम
स्वपक्षविवरणस्य द्वितीयबिन्दुः. अत्र किं उक्तं, यदि वाक्यलेखने विराम मध्ये रिक्तस्थानस्य योजनं भवतु वा न वा, सन्धिः तु करणीया एव वाक्यसंस्कारार्थम् इति द्वितीयबिन्दुः. प्रथमबिन्दुः पुनः स्मारयामि, रिक्तस्थानतः न किमपि तावदुच्चारणभेदो दृश्यते इति. इदानीं तृतीयम् अन्तिमबिन्दुः मम स्वचिन्तनविवरणे श्राव्यते. मतमिदं मया अङ्गीकृतं, पुरातनकाव्येषु शास्त्रेषु च तादृश एव प्रयोगो दृश्यते गद्येष्वपि. तदनुसरणे पठनवेगस्य स्पष्टतायाश्च ग्लानिर्माभूद् मादृशेषु प्रारम्भस्तरकौशलवत्स्विति च इष्ठा. यत्र यत्र सन्धिकरणेन मादृशेषु सावगमनपठनवेगहानिर् अनिवार्या, तत्र तत्र तु मया बहुशः सन्धि न क्रियते. यथा च इच्छा इति लिखितवान् पूर्वं, न तु चेच्छा इति. सम्भावना एव इति पूर्वं कदाचित् लिखितवान्, न तु सम्भावनैव इति. एवं तथा स्थितस्य मे भाति. अभ्यासोद्भवता नूनं रुचिर्लिपौ च भोजने, रुचिरन्यापि जायेत क्रमशोनूत्नसेवने. अतृप्तायां विपरीतपक्षे दृष्ट्वा स्थितोऽहं खलु स्वपूर्वपक्षे. न मन्यतां तत्र मदादिदोषं, स्यात्तत्र निष्ठानुभवे प्रकृष्टा. पुनः पठामि, सम्यक् न पठितवान् इति अतृप्तोऽस्मि. अतृप्ततायां विपरीतपक्षे दृष्ट्वा स्थितोऽहं खलु पूर्वपक्षे. न मन्यतां तत्र मदादिदोषं, स्यात्तत्र निष्ठानुभवे प्रकृष्टा. एवं तृतीयबिन्दोः सारांशम् अहं वदामि. तृतीयबिन्दौ अहं स्वस्य वर्तमानचिन्तनस्य स्वस्य निश्चयं सूचयन्नस्मि. अहं यथा पूर्वं सूचितवान्, हरिरस्ति इति सन्धिं कृत्वा भूषः सर्वत्र न, भूषः यत्र मादृशेषु पठनवेगे हानिर्यत्र न भवति तत्र सन्धिं कृत्वा, परन्तु रिक्तस्थानमपि योजयित्वा लेखनं कार्यम् इति स्वस्य निश्चयं सूचयन् अस्मि. तत्र तु अन्यपक्षे अतृप्तिः कारणं अनुभावस्य अभावः च, न तु मदादिदोषः इति किमपि पद्येन सूचितवान् अस्मि. एवं तत्र विरमामि. भवतां चिन्तना या कापि भवतु, चिन्तनं यत्किमपि भवतु, लिखन्तु. नाम मम पठने अपि भवद्भिः लक्षितमेव स्यात् यत् मया न अधिकं ज्ञातं पठनविधानम् इति. तथापि किमपि क्रमशः एव वर्धते बलं सर्वासु कलासु इति चिन्तयामि अहम्. एवं कस्यां दिशायां गमनम् उचितम् इति चिन्त्यमेव सर्वैरपि प्रारम्भिकस्तरे स्थितैरपि मादृशैः, न केवलं पण्डितादिभिः. एवं तर्हि अहमत्र विरमामि. शुभमस्तु.